जयति पराशरसूनुः सत्यवती हृदयनन्दनो व्यासः यस्यास्य कमलगलितं वाङ्मयमृतं जगत्पिबति। अत्र सावित्र्याः यमस्य च संवादः प्रचलति। एतावत्पर्यन्तं सावित्र्या वरद्वयं पृष्टम्। एकं तु तस्याः श्वशुरस्य दृष्टिशक्तिः पुनः प्राप्यतामिति, ततः परं राज्यं प्राप्यतामिति इति वरद्वयं तया पूर्वं पृष्टम्। इदानीम् एवमेव पुनः सा तत्र यमस्य पृष्ठतः एव गच्छति, वदति च यावत्पर्यन्तं भवान् यावत्पर्यन्तं मम भर्तारं नयति तावत्पर्यन्तम् अहमपि आगच्छामि इति। तत्र यमः वदति, पिपासितस्येव भवेद्यथा पयस्तथा त्वया वाक्यमिदं समीरितं, विना पुनः सत्यवतोऽस्य जीवितं वरं वृणीष्वेह शुभे यदिच्छसि इति। तत्र पूर्वं सावित्र्या कानिचन वाक्यानि उक्तानि आसन्, तया उक्तानि वाक्यानि कथम् आसन् इति इदानीं यमः वदति, पिपासितस्येव भवेद्यथा पयः तथा त्वया वाक्यमिदं समीरितं, भवत्या समीरितं वाक्यं, समीरितम् इत्युक्ते उक्तम्, उच्चारितम् इति, भवत्या उच्चारितं, भवत्या उक्तं यद् वाक्यमस्ति तत् कीदृशं पिपासितस्य यथा पयः तथा, पयः इत्युक्ते जलं, पयः इत्यस्य अर्थद्वयमस्ति, एकं तु जलम् इति, अपरं दुग्धम् इति, क्षीरम् इति। अत्र तु पिपासितस्य यथा जलम् इत्येव अर्थः अत्र उचितः भाति। एवञ्च पिपासितः यथा जलम् इच्छति अथवा पिपासितस्य जलं यथा सन्तृप्तिं जनयति तथा त्वया इदं वाक्यं सन्तृप्तिं जनयति, तृप्तिं जनयति, सन्तोषं जनयति। विना पुनः सत्यवतोऽस्य जीवितं वरं वृणीष्वेह शुभे यदिच्छसि। अतः इदानीं पुनरेकं वरं पृच्छतु, किन्तु सत्यवतः जीवितं विहाय अन्यद् यत्किमपि भवती प्रष्टुं शक्नोति। सत्यवतः जीवितं मा पृच्छतु, तत्तु सः पुनः पुनः वदति, यमः पुनः पुनः एतत्तु आरम्भे एव वदति वरदानात् पूर्वमेव, सत्यवतः जीवितं विहाय अन्यद् यत्किमपि प्रष्टुं शक्नोति इति। सत्यवतः अस्य जीवितं विना पुनः यत्किमपि वरं वृणीष्व, वृणीष्व इति ज्ञायते खलु, तत्र वृणीते इति तत्र लट्लकार्यरूपं, तस्य लोट्लकारे मध्यमपुरुषे एकवचनरूपम्। हे शुभे यदिच्छसि तद् वृणीष्व, तादृशं वरं वृणीष्व इति। तदा सावित्री वदति, सावित्री उवाच, ममानपत्यः पृथिवीपतिः पिता भवेत् पितुः पुत्रशतं तथोरसं, कुलस्य सन्तानकरं च यद्भवेत् तृतीयमेतत्। तृतीयमेतद्वरयामि ते वरम्। इदानीं तृतीयं वरं पृच्छति सा, मम अनपत्यः पृथिवीपतिः पिता औरसं भवेत् पितुः पुत्रशतं तथा औरसं। मम पिता पृथिवीपतिः अस्ति, पृथिवीपतिः मम पिता अनपत्यः अस्ति, अनपत्यः इत्युक्ते इदानीं पुत्ररहितः अस्ति, पुत्ररहितः इत्युक्ते एषा तु पुत्री अस्ति किन्तु तत्र पुत्राः न सन्ति, इत्युक्ते अग्रे राज्यभारस्य निर्वहणार्थं पुत्राः अपेक्षिताः तथा पुत्राः तस्य न सन्ति। तेन कारणेन पितुः औरसं पुत्रशतं भवेत्। औरसं पुत्रशतम् इत्युक्ते तस्य
स्वीयम् औरसपुत्राः इत्युक्ते तस्मादेव जाताः पुत्राः इति इत्युक्ते पुत्राः तत्र दशविधाः इति तत्र धर्मशास्त्रेषु उच्यते इत्युक्ते दत्तकरूपेण स्वीकृताः अपि पुत्राः भवन्ति तथैव नियोगेन प्राप्ताः अपि पुत्राः एव भवन्ति तत्र दत्तकम् इत्युक्ते अडॉप्टेड इति यदुच्यते ते अपि पुत्राः इत्येव परिगण्यन्ते किन्तु ते औरसपुत्राः न औरसपुत्राः इत्युक्ते स्वयं एतस्मादेव जाताः पुत्राः तादृशाः एव अपेक्षिताः इति कदाचित् तत्र नियोगेन प्राप्ताः पुत्राः भवितुम् अर्हन्ति नियोगः इत्युक्ते तत्र वयम् एतस्य उत्तमम् उदाहरणं महाभारते पश्यामः तत्र अम्बिकायाः अम्बालिकायाश्च व्यासात् जाताः पुत्राः धृतराष्ट्रः पाण्डुः इत्यादयः एते सर्वे वस्तुतः विचित्रवीर्यस्य औरसपुत्राः न किन्तु विचित्रवीर्यस्य पुत्राः इत्येव ते परिगण्यन्ते विचित्रवीर्यस्य उत्तराधिकारः एतेषां पुत्राणामेव इत्युक्ते विचित्रवीर्यस्य औरसपुत्रः यदि स्यात् तर्हि तेषां यः अधिकारः भवति स एव अधिकारः इदानीं नियोगेन व्यासात् जातानां धृतराष्ट्रस्य पाण्डोः अथवा यस्य कस्यापि स एव अधिकारः भवति तदेव स्थानं भवति तथैव तत्र कुन्त्याम् अथवा माद्र्यां ये पाण्डवाः जाताः तेपि वस्तुतः पाण्डोः औरसपुत्राः न तत्र युधिष्ठिरः यमात् जातः भीमः वायोः जातः अर्जुनः इन्द्रात् जातः तथैव नकुलसहदेवौ माद्र्याम् अश्विनाभ्यां तौ यमलौ खलु अश्विनाभ्यां जातौ किन्तु तन्नाम तत्र एते पञ्चजनाः अपि नियोगेनैव उत्पन्नाः तथापि पाण्डोः पुत्राः इत्येव परिगण्यन्ते अतः पाण्डवाः पाण्डोः औरसपुत्राः न अपि तु नियोगात् जाताः नियोगेन जाताः पुत्राः एवञ्च पुत्राः बहुविधाः भवन्ति अतः अत्र इदानीम् एषा किं वदति मम पितुः औरसाः पुत्राः एव अपेक्षिताः इति कति पुत्राः पुत्रशतं पुत्राणां शतं पुत्रशतम् इत्युक्ते शतं पुत्राः इत्यर्थः तावन्तः पुत्राः भवेयुः कुलस्य सन्तानकरञ्च यद्भवेत् तृतीयमेतद्वरयामि ते वरं किमर्थं यत् पुत्रशतं मम पितुः जायते तत् पुत्रशतं कुलस्य सन्तानकरञ्च भवेत् तत्र कुलस्य अस्माकं यः वंशः अस्ति तस्य वंशस्य अनुवर्तनार्थं तस्य वंशपरम्परायाः अनुवर्तनार्थं तत् पुत्रशतं भवेत् तृतीयमेतद् वरयामि ते वरम् एतत् वरम् अहं वरयामि इत्युक्ते प्रार्थये इति तर्हि एतद्वरं तृतीयमस्ति तदा यमः वदति कुलस्य सन्तानकरं सुवर्चसं शतं सुतानां पितुरस्तु ते शुभे कृतेन कामेन नराधिपात्मजे निवर्त दूरं हि पथस्त्वमागता कुलस्य सन्तानकरं सुवर्चसं शतं सुतानां पितुरस्तु ते शुभे हे शुभे ते पितुः सुतानां शतम् अस्तु इत्युक्ते सुतानां शतं जायताम् सुतानां शतं जायताम् इत्युक्ते शतं सुताः जायन्ताम् इति ते कीदृशाः कुलस्य सन्तानकराः अत्र सन्तानकरं सुवर्चसम् इति नपुंसकलिङ्गे किमर्थमस्ति सुतानां शतम् इत्यत्र शतम् इत्यनेन सह अन्वयः तेषां यतोहि शतम् इति शब्दः नपुंसकलिङ्गे एकवचने अस्ति अत्र
यतो हि संख्यावाचकत्वेन शतम् शब्दः प्रयुक्तः सुवर्चसम् इत्युक्ते सुष्टु सुष्टु वर्चः येषां सुष्टु वर्चः यस्य तत् सुवर्चसम् सुष्ठु वर्चः यस्य तत् सुवर्चसम् यस्य सः सुवर्चसः यस्य सा सुवर्चसा इत्येवं भवति कृतेन कामेन नराधिपात्मजे निवर्त दूरं हि पतस्त्वमागता कृतेन कामेन इत्युक्ते प्राप्तेन कामेन इदानीं भवत्याः यदपेक्षितमस्ति तत् प्राप्तम् अतः हे नराधिपात्मजे हे राजपुत्री निवर्त प्रतिगच्छ दूरं हि पथस्त्वमागता त्वं दूरं पथमागता दूरं हि पथस्त्वमागता पथः दूरं त्वम् आगता इति पथः इति तत्र पञ्चमी विभक्तिः पथः इत्युक्ते मार्गात् इति पथिन् इति शब्दस्य पञ्चम्याम् एकवचनान्तं रूपम् इत्युक्ते भवत्याः यः मार्गः अस्ति भवत्या गन्तव्यः मार्गः तस्मात् मार्गात् भवती अतिदूरम् आगता अस्ति अतः निवर्त प्रतिगच्छ इति कुलस्य सन्तानकरं सुवर्चसं शतं सुतानां पितुरस्तु ते शुभे कृतेन कामेन नराधिपात्मजे निवर्त दूरं हि पथस्त्वमागता इदानीं सावित्री वदति न दूरमेतन् मम भर्तृसन्निधौ मनो हि मे दूरतरं प्रधावति अथ व्रजन्ने वगिरं समुद्यतां मयोच्यमानां शृणु भूय एव च न दूरमेतन् मम भर्तृसन्निधौ भर्तृसन्निधौ मम एतत् दूरं न इत्युक्ते भर्ता मम सन्निधौ अस्ति इति कारणेन अथवा भर्तुः सन्निधौ अहमस्मि इति कारणेन एतत् दूरम् इति मम न भाति मनोहि मे दूरतरं प्रधावति मम मनः तु इतोपि दूरं प्रधावति दूरतरम् इत्युक्ते इतोप्यधिकदूरम् इति मम मनः गच्छति अथ व्रजन्नेव गिरं समुद्यतां मया उच्यमानां शृणु भूय एव च अतः व्रजन्नेव भवान् गच्छन्नेव समुद्यतां समुद्यता इत्युक्ते मया इदानीं अत्र मया प्रस्तूयमानं समुद्यतां मया उच्यमानां समुद्यताम् इत्युक्ते समुद्यता इत्युक्ते अत्र प्रसङ्गानुसारम् अस्मिन् प्रसङ्गे आगतां मया उच्यमानां गिरं वाचं भूयः एव शृणु पुनः शृणु भूयः इत्युक्ते पुनः तत्र गिरम् इति पदं जानन्ति खलु तत्र गीः गिरौ गिरः गिरम् इति द्वितीयविभक्तौ एकवचनं गिर् इति शब्दः अथ व्रजन्ने वगिरं समुद्यतां मयोच्यमानां शृणु भूय एव च अनन्तरम् एवं एकक्षणं पुटम्
क्षम्यतां तत्र अग्रिमपुटं प्रति गतवान् विवस्वतस्त्वं तनयः प्रतापवान् ततो हि वैवस्वत उच्यते बुधैः उच्यसे बुधैः समेन धर्मेण चरन्ति ताः प्रजाः ततस्तवेहेश्वर धर्मराजता। अत्र प्रतिवारमपि यदा एषा किमपि कमपि विषयं यदा एषा वक्तुम् इच्छति तदा आदौ यमस्य किञ्चित् प्रशंसां करोति तदानीं यमः अपि सन्तुष्टः भवति पुनः एतस्याः पातिव्रत्यं दृष्ट्वापि सः सन्तुष्टः भवति यदा एषा यमस्य किञ्चित् प्रशंसामपि करोति तदानीम् इतोपि सन्तुष्टः भवति सः किमपि वरं पृच्छतु इति वदति एवमेव अत्र प्रचलति इदानीमपि सा वदति इदानीं किञ्चित् यमस्य प्रशंसां कुर्वती सा इदं वाक्यं वदन्ती अस्ति विवस्वतस्त्वं तनयः प्रतापवान् त्वं प्रतापवान् त्वं विवस्वतः तनयः विवस्वान् इत्युक्ते सूर्यः तस्य विवस्वतः षष्टिविभक्तौ एकवचनान्तं रूपं सूर्यस्य तनयः इति विवस्वत् इति प्रातिपदिकं तत्र विवस्वान् विवस्वन्तौ विवस्वन्तः इति रूपाणि विवस्वतस्त्वं तनयः प्रतापवान् प्रतापवान् प्रतापशाली पराक्रमी ततो हि वैवस्वत उच्यसे बुधैः अतः त्वं वैवस्वतः इति उच्यसे विवस्वतः अपत्यं पुमान् वैवस्वतः इति समेन धर्मेण चरन्ति ताः प्रजाः समेन धर्मेण चरन्ति अत्र ताः प्रजाः इति द्वितीयविभक्तौ बहुवचने अस्ति ताः प्रजाः त्वं समेन धर्मेण न क्षम्यताम् ताः प्रजाः समेन धर्मेण चरन्ति तव सर्वाः अपि प्रजाः समेन धर्मेण चरन्ति इति कारणेन इत्युक्ते यथा ते समानं धर्मं पालयेयुः तथा त्वं करोषि इति कारणेन तव धर्मराजत्वं तेन कारणेन हे ईश्वर तव धर्मराजत्वं धर्मराजता सिद्धा तेन कारणेनैव भवान् धर्मराज भवन्तं धर्मराजः इति सर्वे आह्वयन्ति इति यमस्य प्रशंसां किञ्चित् करोति ततः परम् आत्मन्यपि न विश्वासस्तथा भवति सत्सुयः तस्मात् सत्सुविशेषेण सर्वः प्रणयमिच्छति आत्मन्यपि न विश्वासः तथा भवति सत्सुयः जनानां सतां विषये इत्युक्ते सज्जनानां विषये तावान् विश्वासः भवति यावान् विश्वासः स्वयम् आत्मन्यपि न भवति स्वविषयेपि यावान् विश्वासः जनानां न भवति तावान् विश्वासः सतां विषये भवति सन्तः इत्युक्ते सज्जनाः सज्जनानां सतां सज्जनानां विषये तावान् विश्वासः भवति तस्मात् सत्सु विशेषेण सर्वः प्रणयमिच्छति तेन कारणेन सर्वेपि सत्सु प्रणयम् इच्छन्ति अत्र सर्वः इति शब्दः एकवचने प्रयुक्तः अतः इच्छति इति सर्वः इत्युक्ते सर्वः अपि लोकः इत्युक्ते सम्पूर्णः लोकः सम्पूर्णः विश्वः इति तात्पर्येण सर्वः इति इत्युक्ते सर्वे इत्येव तात्पर्यं सर्वे जनाः सत्सु प्रणयम् इच्छन्ति प्रणयः इत्युक्ते प्रीतिः स्नेहः सत्सु स्नेहम् इच्छन्ति सर्वेपि जनाः सौहृदात् सर्वभूतानां विश्वासो नाम जायते तस्मात् सत्सु विशेषेण विश्वासं कुरुते जनः
सर्वेषां अपि भूतानां इत्युक्ते सर्वेषां प्राणिनां विशेषरूपेण सर्वेषां मनुष्याणां विश्वासः कथं जायते सौहृदात् इत्युक्ते मित्रत्वात् यत्र मैत्री भवति तत्र विश्वासः जायते मैत्री कुत्र जायते सतां विषये जायते ये सज्जनाः सन्ति तेषु मैत्री जायते अन्यत्र मैत्री न जायते सज्जनानां विषये एव मैत्री जायते तेन कारणेन तत्रैव विश्वासोपि जायते तेन कारणेन सत्सु विशेषेण विश्वासं कुरुते जनः अतः एव सतां विषये एव जनाः विश्वासं कुर्वन्ति किमर्थं सत्सु एव सौहृदं जायते मैत्री जायते अतः तत्रैव जनाः सर्वेपि विश्वासं कुर्वन्ति तदा यमः वदति उदाहृतं ते वचनं यदंगने शुभेन तादृक् त्वदृते श्रुतं मया अनेन तुष्टोऽस्मि विनास्य जीवितं वरं चतुर्थं वरयस्व गच्छ च इदानीं सा वदति उदाहृतं यमः वदति इदानीं उदाहृतं ते वचनं यदंगने शुभेन तादृक् त्वदृते श्रुतं मया त्वदृते इत्युक्ते त्वां विहाय अन्यस्मात् कस्मात् कस्माच्चिदपि तादृक् वचनम् इत्युक्ते इदानीं भवत्या यद् वचनम् उदाहृतम् उदाहृतम् इत्युक्ते उक्तम् इति एतादृशं वचनं मया अन्यत्र कुत्रापि न श्रुतम् अनेन तुष्टोऽस्मि विनास्य जीवितं वरं चतुर्थं वरयस्व गच्छ च अनेन तुष्टोऽस्मि इत्युक्ते तव अनेन वचनेन अहं तुष्टः अस्मि अतः एतस्य जीवितं विहाय अन्यं यं कमपि वरम् अथवा यत्किमपि वरम् अत्र नपुंसकलिङ्गे अस्ति एतस्य जीवितं विहाय अन्यद् यत्किमपि वरं वृणीष्व वरयस्व अत्र वरयते इति क्रियापदं वरयस्व वरयति वरयते इति रूपद्वयमपि उभयपदी अस्ति तत् अतः अत्र आत्मनेपदीरूपं प्रयुक्तं वरयस्व इति अस्तु इदानीं चतुर्थं वरं दातुं यमः सिद्धः जातः तदा सावित्री वदति ममात्मजं सत्यवतस्तथौ रसं भवेदुभाभ्यामिह यत्कुलोद्वहम् शतं सुतानां बलवीर्यशालिनां इदं चतुर्थं वरयामि ते वरम् सावित्री वदति मम आत्मजं सत्यवतः तथा औरसं भवेदुभाभ्याम् इह यत् कुलोद्वहम् मम आत्मजं मम आत्मजः अपेक्षितः पुत्रः अपेक्षितः पुत्रः अपेक्षितः चेत् इदानीं सत्यवान् मृतः अस्ति तर्हि पुत्रः अपेक्षितः इत्युक्ते अस्तु इति सः यमः वदेत् किन्तु पुत्रः कथम् अन्यस्मात् प्राप्तव्यः भवति अथवा दत्तकरूपेण कोऽपि बालः स्वीकरणीयः भवति किन्तु एतस्याः अपेक्षा का केनापि प्रकारेण सत्यवान् पुनः जीवनीयः इति तदर्थम् एषा उपायं कुर्वती अस्ति अतः सा वदति सत्यवतः तथा औरसम् आत्मजं कीदृशः आत्मजः सत्यवतः औरसः आत्मजः अपेक्षितः मम एतत् कदा सम्भवति सत्यवान् पुनः जीवितः चेदेव सम्भवति सा एव अपेक्षा एतस्याः भवेदुभाभ्याम् इह यत् कुलोद्वहम् अतः आवाभ्याम् उभाभ्याम् यत् यः पुत्रः जन्यते यत् कुलोद्वहम् तत्र कुलस्य उद्वहम् अत्र सर्वत्रापि आत्मजम् इति शब्दः नपुंसकलिङ्गे प्रयुक्तः आत्मजम् इत्युक्ते अपत्यम् अपत्यम् इति यथा नपुंसकलिङ्गे अस्ति तथैव आत्मजम् इत्यपि नपुंसकलिङ्गे अत्र प्रयुक्तम्
अतः सर्वाण्यपि तत्संबद्धानि पदानि नपुंसकलिंगे सन्ति कुलोद्वहम् इति कुलस्य उद्वह इत्युक्ते कुलस्य अग्रे कुलं यः अनुवर्तयति तादृशः आत्मजः अपेक्षितः शतं सुतानां बलवीर्य शालिनाम् इदं चतुर्थं वरयामि ते वरं कति सुताः अपेक्षिताः शतं सुताः सुतानां शतं अपेक्षितं कीदृशानां सुतानां शतं बलवीर्यशालिनां सुतानां शतं अपेक्षितम् इत्युक्ते बलवीर्यशालिनः शतं सुताः अपेक्षिताः इदं चतुर्थं वरयम् अहम् इदं चतुर्थं वरम् अहं वरयामि इति सः इदानीं चतुर्थं वरं पृच्छति तदा यमः वदति शतं सुतानां बलवीर्यशालिनां भविष्यति प्रीतिकरं तवावले परिश्रमस्ते न भवन् नृपात्मजे निवर्त दूरं हि पथस्त्वमागता इदानीं यमः न चिन्तयति एषा किं पृष्टवती इति अस्तु इति साक्षात् वदति बलवीर्यशालिनां सुतानां शतं तव भविष्यति पुनः कीदृशं प्रीतिकरं प्रीतिः इत्युक्ते तृप्तिः इत्यर्थः प्रीणि तर्पणे इति धातुः तस्मात् प्रीतिः इत्युक्ते तृप्तिः इत्यर्थः सन्तुष्टिः इति इत्युक्ते भवत्याः सन्तुष्टिजनकाः भवत्याः तृप्तिजनकाः बलवीर्यशालिनः शतं पुत्राः भविष्यन्ति परिश्रमस्ते न भवन् नृपात्मजे ते परिश्रमः न भवत् अत्र न तत्र न भवत् इत्युक्ते न अभवत् इत्यत्र अ इत्यस्य लोपः जातः न भवत् इत्येवम् अवशिष्टम् अत्र लोट्लकारार्थे लङ्लकारस्य प्रयोगः कृतः वस्तुतः लोट्लकारार्थे लुङ्लकारस्य प्रयोगः एवं रीत्या क्रियते किन्तु तत्र प्रयोगः कीदृशः भवति मा इत्यनेन सह भवति मा भूत् इति किन्तु अत्र मा इत्यस्य प्रयोगः नास्ति चेदपि तादृशः प्रयोगः कृतः इत्येकं द्वितीयम् अत्रापि लोट्लकारार्थे लुङ्लकारस्य प्रयोगः प्रसिद्धः अत्र लङ्लकारस्य प्रयोगः कृतः इति तत्र उभयविधम् आर्षत्वम् अत्र उभयविधम् आर्षत्वम् इति न तत्र एतत् द्वयमपि आर्षम् भवतु नाम अर्थविषये वयं चिन्तयामः परिश्रमस्ते न भवन् नृपात्मजे हे नृपात्मजे तव परिश्रमः न भवत् तव परिश्रमः मा भवतु निवर्त दूरं हि पथस्त्वमागत त्वं पथः दूरम् आगत त्वं मार्गात् अतीव दूरम् आगत इति सः वदति यमः वदति तदा सावित्री वदति सतां सदा शाश्वतधर्मवृत्तिः संतो न सीदन्ति न च व्यथन्ति सतां सद्भिर्नाफलः संगमोऽस्ति सद्भ्योभयं नानुवर्तन्ति सन्तः अत्र एतत् विषमवृत्तमस्ति विषमवृत्तम् इत्युक्ते तत्र सर्वेषु पादेषु समानलक्षणानि न भवन्ति महाभारते तत्र एतादृशाः बहवः श्लोकाः सन्ति भगवद्गीतायामपि अस्ति तत्र न चैतद्विद्मः कतरन्नो गरीयो न चैतद्विद्मः कतरन्नो गरीयो विस्मृतवान् अग्रिमपङ्क्तिं तत्र तत्रापि किञ्चित् वैषम्यं तन्नाम तत्र सर्वाः पङ्क्तयः समानलक्षणयुक्ताः न सन्ति
आर्षकाव्येषु एतद् वयं बहुत्र पश्यामः अत्रापि तथा भवतु नाम सतां सदा शाश्वतधर्मवृत्तिः संतो न सीदन्ति न च व्यथन्ति सर्वदापि सतां सज्जनानां शाश्वतधर्मवृत्तिः भवति ते तु धर्मे शाश्वतं तिष्ठन्ति धर्मे शाश्वतं ते वर्तन्ते इत्युक्ते धर्मस्य पालनं ते सर्वदापि शाश्वत कुर्वन्ति सर्वदापि कुर्वन्ति संतो न सीदन्ति न च व्यथन्ति संतः कदापि न सीदन्ति सीद न सीदन्ति इत्युक्ते न नश्यन्ति इति न न च व्यथन्ति ते व्यथां न अनुभवन्ति सतां सद्भिः नाफलसंगमोऽस्ति यदि सतां सद्भिः संगमः भवति तर्हि सः अफलः न भवति निष्फलः न भवति सः सर्वदापि फलवान् एव भवति संगमः यदा कदापि सतां सज्जनानां सद्भिः अन्यैः सज्जनैः सह संगमः भवति तर्हि सः कदापि अफलः न भवति कदापि निष्फलः न भवति तन्नाम सर्वदापि सफलः एव भवति सद्भ्यो भयं नानुवर्तन्ति संतः संतः कदापि सद्भ्यः भयं न प्राप्नुवन्ति न अनुवर्तन्ति इत्युक्ते न प्राप्नुवन्ति इत्यत्र सतां सद्भिः नाफलः संगमोऽस्ति सद्भ्यो भयं नानुवर्तन्ति संतः इदानीम् एतत् किं सावित्री वदति अत्र सज्जनानां विषये सा वदन्ती अस्ति सज्जनानां एतादृशी स्थितिः भवति सज्जनानां एषः स्वभावः भवति ते सर्वदापि धर्मे वर्तन्ते ते कदापि न नश्यन्ति ते कदापि दुःखिताः न भवन्ति सज्जनैः सह सज्जनानां सङ्गमः यदि भवति तर्हि तस्य किञ्चित् फलं भवत्येव तथैव सज्जनाः कदापि सज्जनेभ्यः भीतिं न अनुभवन्ति एतत् सर्वं किमर्थं सा वदन्ती अस्ति इति पश्यामः अग्रे संतो हि सत्ये ननयन्ति सूर्यं संतो भूमिं तपसा धारयन्ति संतो गतिर्भूत भव्यस्य राजन् सतां मध्ये नावसीदन्ति संतः संतः हि सत्येन नयन्ति सूर्यं सूर्यस्य सूर्यं के नयन्ति वस्तुतः संतः एव नयन्ति भूमिं के धारयन्ति संतः एव धारयन्ति कथम् इत्युक्ते सत्येन ते सूर्यमपि नयन्ति सत्यस्य बलेन संतः सूर्यं नयन्ति तथैव तपसः बलेन संतः भूमिं धारयन्ति तपसा संतः भूमिं तपसा धारयन्ति तन्नाम तपोबलेन संतः भूमिमपि उन्नीय तिष्ठन्ति भूमिं धारयन्ति संतो गतिर्भूत भव्यस्य राजन् हे राजन् संतः एव भूतस्य भव्यस्य भव्यम् इत्युक्ते भविष्यत् भूतम् इत्युक्ते पास्ट् भव्यम् इत्युक्ते फ्यूचर् भवत् इत्युक्ते वर्तमानं प्रेसेंट इति तत्र भूत भव्य भवत् प्रभुः इति अस्ति खलु विष्णुसहस्रनाम्नि भूत भव्य भवत् प्रभुः तत्र भूत शब्दस्य भूतं पास्ट् भव्य शब्दस्य भविष्यत् फ्यूचर इति भवत् इत्यस्य वर्तमानम् इति प्रेसेंट इति इत्युक्ते तेषां त्रयाणां प्रभुः विष्णुः इति अत्र सन्तः एव भूतस्य भविष्यस्य च गतिः
अतः हे राजन् सतां मध्ये नावसीदन्ति सन्तः सन्तः सतां मध्ये न अवसीदन्ति न नश्यन्ति अवसीदन्ति इत्युक्ते तत्र दुःखिताः न भवन्ति इति व्याख्याने उक्तम् अस्तु एतदेव सा पुनः वदन्ती अस्ति अनन्तरम् इदानीं सा इतोपि बहूनि वाक्यानि वदति आर्यजुष्टमिदं वृत्तम् इति विज्ञाय शाश्वतम् सन्तः परार्थं कुर्वाणानावेक्षन्ति परस्परम् आर्यजुष्टम् आर्यैः जुष्टम् आर्यैः सेवितम् जुष्टम् इत्युक्ते सेवितम् जुषति इति क्रियापदम् सेवते इत्यर्थः सेवम् इत्युक्ते तैः अनुसृतम् इत्यर्थः आर्यजुष्टमिदं वृत्तम् वृत्तम् इत्युक्ते एतद् वर्तनम् एतत् कण्डक्ट् अथवा एतत् बिहेवियर् इति वृत्तम् इत्युक्ते इति विज्ञाय शाश्वतम् एतत् शाश्वतं वृत्तम् आर्यैः जुष्टम् आर्यैः अनुसृतम् सन्तः परार्थं कुर्वाणानावेक्षन्ति परस्परम् दृष्ट्या न अवेक्षन्ति इति ते कदापि एकः अपरं स्वार्थदृष्ट्या न पश्यति इति एवम् सन्तः परार्थं कुर्वाणानावेक्षन्ति परस्परम् न च प्रसादः सत्पुरुषेषु मोघो न चाप्यर्थो नश्यति नापि मानः यस्मादेतन्नियतं सत्सु नित्यं तस्मात् सन्तो रक्षितारो भवन्ति न च प्रसादः सत्पुरुषेषु मोघः सत्पुरुषेषु प्रसादः न मोघः सत्पुरुषेषु यः प्रसादः भवति इत्युक्ते सत्पुरुषाः यदि प्रसन्नाः भवन्ति तर्हि सः मोघः न भवति मोघः इत्युक्ते व्यर्थः अमोघः इति शब्दः अस्ति खलु अमोघः इति शब्दस्य न व्यर्थः इति मोघः इति शब्दस्य व्यर्थः इति अर्थः सत्पुरुषाणां प्रसादः इत्युक्ते सत्पुरुषाः यदि प्रसन्नाः भवन्ति तर्हि सः कदापि मोघः न भवति कदापि व्यर्थः न भवति न चाप्यर्थो नश्यति नापि मानः सन्तः कदापि कस्यापि अर्थस्य नाशं न कुर्वन्ति कस्यापि मानस्यापि नाशं न कुर्वन्ति इत्युक्ते सतां व्यवहारेण सतां प्रसादेन सन्तः यदि प्रसन्नाः भवन्ति तर्हि कस्यापि अर्थः न नश्यति कस्यापि मानः न नश्यति यस्मादेतन्नियतं सत्सु नित्यम् एतत् सर्वदापि सत्सु नियतं नित्यञ्च नित्यम् इत्युक्ते शाश्वतं नियतम् इत्युक्ते तस्यापि अर्थः तु समानः एव तस्मात् सन्तो रक्षितारो भवन्ति अतः सन्तः एव रक्षितारः भवन्ति सन्तः एव सर्वान् रक्षन्ति एकक्षणम् तदा यमः वदति यथा यथा भाषसि धर्मसंहितं मनोनुकूलं सुपदं महार्थवत् तथा तथा मे त्वयि भक्तिरुत्तमा वरं वृणीष्वाप्रतिमं पतिव्रते इदानीं पुनः वदति यथा यथा भाषसि धर्मसंहितं यथा यथा त्वं धर्मसंहितं भाषसि तत्र भाषसे इति भवेत् तन्नाम पाणिनीयप्रयोगे भाषसे इति भवति एषः अर्षप्रयोगः भाषसि इति अत्र परस्मैपदिरूपं प्रयुक्तं मनोनुकूलं सुपदं महार्थवत् भवति सुपदं भाषसे सुपदम् इत्युक्ते तत्र भवत्या यदुच्यते तत्र शोभनानि पदानि भवन्ति मनोनुकूलानि मनोनुकूलं वाक्यं भवति भवत्याः इत्युक्ते मनसः इष्टं भवति तथैव महार्थवत् अर्थयुक्तम्
यत्किमपि भवति वदति तत् अर्थयुक्तं मीनिंगफुल भवति। तथा तथा मे त्वयि भक्तिरुत्तमा, यथा यथा भवति एतादृशानि वाक्यानि वदति तथा तथा मम त्वयि उत्तमा भक्तिः उत्पद्यते। अतः वरं वृणीष्व अप्रतिमं पतिव्रतेः पतिव्रते, अप्रतिमं वरं वृणीष्व, अप्रतिमं इत्युक्ते अतिविशिष्टं, यत्किमपि वरं वृणीष्व, प्रार्थयस्व, पृच्छतु इति वदति। तदा सावित्री वदति, सावित्री उवाच, नते पवर्गः सुकृतात् विना कृतस्तथा यथान्येषु वरेषु मानद, वरं वृणे जीवतु सत्यवानयं यथा मृता ह्येवमहं पतिं विना। नते अपवर्गः सुकृतात् विना कृतः, ते अपवर्गः सुकृतात् न विना कृतः, तथा यथा अन्येषु वरेषु मानद। अत्र एकक्षणम् अहं तत्र अर्थं पश्यन्नस्मि। तव अपवर्गः, अपवर्गः इति शब्दस्य वस्तुतः बहवः अर्थाः सन्ति, अत्र समाप्तिः इत्यपि अर्थः अस्ति। अपवर्गः इति शब्दस्य, अपवर्गः इति शब्दस्य मोक्षः इत्यर्थः अस्ति, समाप्तिः इत्यर्थः अस्ति, अत्र समाप्तिः इत्यर्थः स्वीकरणीयः, तदा एव वयं तत्र अन्वयं कर्तुं शक्नुमः। तव अपवर्गः, तव अपवर्गः इत्युक्ते त्वया दत्तस्य वरस्य समाप्तिः इत्युक्ते वरस्य सिद्धिः, सुकृतात् न विना कृतः। सुकृतम् इत्युक्ते तत्र व्याख्याने उक्तरीत्या पुण्यमयदाम्पत्यसंयोगः इति। सुकृतम् इति शब्दस्य वस्तुतः पुण्यम् इत्यर्थः, किन्तु अत्र केवलं सुकृतम् इति शब्दस्य तत्र पुण्यमयदाम्पत्यसंयोगः इति एवम् अर्थः तत्र व्याख्याने उक्तः, तथैव स्वीकुर्मः। अतः इदानीं अन्तिमं वरं यदस्ति तस्य समाप्तिः कदा भवति, मम सत्यवतः च दाम्पत्यसंयोगः भवति चेदेव भवति। अतः अन्तिमस्य वरस्य अपवर्गः समाप्तिः सुकृतात् न विना कृतः इत्युक्ते दाम्पत्य आवयोः दाम्पत्यसंयोगात्, मम सत्यवतः च दाम्पत्यसंयोगात् न विना कृतः। न विना कृतः इत्युक्ते तद्विना न भवति इत्यर्थः। तथा यथा अन्येषु वरेषु मानद अन्येषु वरेषु एषा अपेक्षा नास्ति, अन्येषां वराणां परिपूर्तिः एतद्विनापि चलति। तदर्थं सत्यवान् जीवेदिति नियमः कोऽपि नास्ति, सत्यवान् न जीवति चेदपि भवता दत्तानाम् अन्येषां वराणां परिपूर्तिः भवति। इदानीं वस्तुतः भवतः आशयः कः, सत्यवतः जीवितं विहाय अन्यद् यत्किमपि अहं पृच्छामि तद् भवान् दातुं सिद्धः अस्ति। मया पूर्वं त्रीणि वराणि यानि पृष्टानि तेषां वराणां परिपूर्तिः सत्यवतः जीवनं विनापि भवितुम् अर्हति।
किन्तु इदानीम् अन्तिमः वरः यः अस्ति तस्य अपवर्गः इत्युक्ते तस्य परिपूर्तिः सत्यवतः जीवनं विना भवितुं नार्हति। अतः इदानीम् अन्तिमवरः यः अस्ति अथवा अन्तिमं वरं यदस्ति तत् पूर्ववरम् इव न, अतः इदानीं सत्यवान् भवता जीवनीयः एव, सत्यवते भवता पुनः प्राणाः दातव्याः। वरं वृणे जीवतु सत्यवानयम्, अहं वरं वृणे, अहं वरं प्रार्थये। किमिति जीवतु सत्यवान् अयम्, अयं सत्यवान् जीवतु, अयं सत्यवान् पुनः जीवं प्राप्नोतु। यथा मृता ह्येवमहं पतिं विना, यथा मृता, यथा इत्युक्ते यस्मात् कारणात् इति, यस्मात् कारण किमर्थम् इति चेत्, किमर्थम् अयं जीवतु इति चेत्, मृताहि एवम् अहं पतिं विना, पतिं विना अहं मृताहि इत्युक्ते पतिं विना अहं मृता इव, पतिं विना अहं जीवितुमेव न शक्नोमि इति। पुनः वदति नकामये भर्तृविना कृता सुखं, नकामये भर्तृविना कृता दिवं, नकामये भर्तृविना कृता श्रियं, न भर्तृहीना व्यवसामि जीवितुम्। नकामये भर्तृविना कृता सुखं, भर्तृविना कृता अहं सुखं न कामये। भर्तृविना कृता इत्युक्ते भर्तृविरहिता इत्यर्थः। भर्तृविना कृता अहं, भर्तृविरहिता अहं सुखं न कामये, सुखं न वाञ्छामि। न कामये भर्तृविना कृता दिवं, दिवं इत्युक्ते स्वर्गं। भर्तृविना कृता अहं दिवम् अपि न कामये, न कामये भर्तृविना कृता श्रियं, भर्तृविना कृता, भर्तृविरहिता अहं श्रियम् इत्युक्ते सम्पदम् अपि न कामये। न भर्तृहीना व्यवसामि जीवितुं, भर्तृहीना अहं जीवितुं न व्यवसामि, व्यवस्यामि इति वस्तुतः पाणिनीयप्रयोगः भवति, अत्र व्यवसामि इति अस्ति, अर्षप्रयोगः इति स्वीकर्तुं शक्यते। व्यवस्यति, व्यवस्यामि, व्यवस्यति इति प्रथमपुरुषे, व्यवस्यामि इत्युक्ते सिद्धा भवामि, सज्जा भवामि इत्यर्थः। व्यवस्यामि इत्युक्ते तत्र पाणिनीयप्रयोगः व्यवस्यामि इति भवति। वरातिसर्गः शतपुत्रता मम, त्वयैव दत्तो ह्रियते च ते, ह्रियते च मे पतिः। वरं वृणे जीवतु सत्यवानयं, तत्तवैव सत्यं वचनं भविष्यति। वरातिसर्गः, वरस्य अतिसर्गः, अतिसर्गः इत्युक्ते दानम् इति, उत्सर्गः, अतिसर्गः इत्युक्ते प्रदानं, दानम् इत्यर्थः। वरस्य दानं, शतपुत्रता मम, मम शतपुत्रता, त्वयैव दत्तः, ह्रियते च मे पतिः इत्युक्ते, एकक्षणम्, सत्यम्, इदानीं भवान्
किंवदन्नस्ति सत्यवतः जीवितं विना यत्किमपि पृच्छतु इति। इदानीं भवान् एव वरं दत्तवान् भवत्याः पुत्राः भवन्तु इति। तत्र पश्यतु, तत्र पश्यन्तु, सा कथं यमं तत्र धर्मेणैव कथं बद्धवती अस्ति इत्युक्ते, यमः तु धर्मराजः इत्युक्ते सर्वमपि धर्मसम्मतमेव लोके भवेदिति सः इच्छति। इदानीम् एतस्यै सः औरसान् पुत्रान् प्राप्नोतु, एतस्यै सः पुत्रान् प्राप्नोतु इति वरं दत्तवान् अस्ति। इदानीं यदि सावित्री अन्यस्मात् पुत्रं प्राप्नोति तर्हि तस्याः पातिव्रत्यस्य भङ्गः भवति, इत्युक्ते सा धर्मभ्रष्टा भवति। इत्युक्ते सावित्री धर्मभ्रष्टा यदि न भवेत् तर्हि यमेन अनिवार्यतया किं करणीयं, सत्यवतः जीवनप्रदानं करणीयं, सत्यवते प्राणाः दातव्याः, सत्यवान् पुनः जीवनीयः। यमस्य इदानीम् अन्यथा गतिरेव नास्ति, तदेव सावित्री वदति, शतपुत्रत्वरूपं वरं भवान् दत्त्वा मम पत्युः प्राणान् न ददामि इति वदति चेत् एतत् न सम्भवति, भवता इदानीम् अनिवार्यतया दातव्यमेव भवति, अतः वरं वृणे जीवतु सत्यवान् अयं, तत्तवैव सत्यं वचनं भविष्यति। इदानीं सत्यवान् जीवति चेदेव भवतः वरं सत्यं भविष्यति, अन्यथा भवतः वरं सत्यं न भविष्यति इति इदानीम् एवम् उक्त्वा सावित्री यमं धर्मपाशेन बद्धवती अस्ति। अग्रे किं प्रवृत्तम् इति मार्कण्डेयः वदति। मार्कण्डेय उवाच, एतद्वयम् अग्रिम कक्षायाम् अनुवर्तयामः। इदानीं प्रश्नाः सन्ति चेत् कृपया पृच्छन्तु। नमस्कारः महोदय। नमस्ते। इदानीं सीदन्ति न वसीदन्ति, इस् दट् लैक् प्रसीद प्रसीद वि यूस् सत्यम्, इट् इस् वाट् इस् एक्चुअली धातुरूपम्? तत्र षड् इति धातुः, तत्र यदि भवति धातुपाठे यदि धातुं द्रष्टुम् इच्छति चेत् तत्र षड्ल इति धातुः भवति, षकारः मूर्धन्यषकारः तत्र भवति। अत्र क्रियापदरूपं सीदति इति यद्यपि अस्ति, सकारः अस्ति, तथापि तत्र धातुः षकारादिः धातुः अस्ति, षड्ल इति धातुः। तत्र सीदति इत्युक्ते नश्यति इत्यर्थः, अवसीदति इत्युक्तेपि नश्यति इत्यर्थः, किन्तु एषा धातुः अथवा एतस्य क्रियापदस्य परिवारः महान् अस्ति। परिवारः इत्युक्ते अहं सर्वदा परिवारः इति यदा वदामि तदानीं तत्र विभिन्नैः उपसर्गैः सह प्रयोगः तस्य। तत्र केचन धातवः भवन्ति, तादृशाः भवन्ति येषां विभिन्नैः उपसर्गैः सह प्रयोगः भवति, यथा इदानीं हरति इति, प्रहरति, विहरति, संहरति, अपहरति, अनुहरति इत्येवं, तत्र परिहरति इत्येवं विभिन्नैः उपसर्गैः सह प्रयोगः, तथैव सीदति इति क्रियापदमपि भवति। तत्र अवसीदति इत्युक्ते सीदति इत्यर्थः, प्रसीदति इत्युक्ते सन्तुष्टः भवति इत्यर्थः, कोऽपि सम्बन्धः एव नास्ति। तथैव विषीदति इत्युक्ते दुःखम् अनुभवति इत्यर्थः, निषीदति इत्युक्ते उपविशति इत्यर्थः। एवम् अस्तु, धन्यवादः। नमस्ते महोदय। नमस्ते विजया भगिनी। औरसम् इति उरसः जातं तथा स्वीकरणीयं वा? सत्यम्, औरसम् इति शब्दस्य अर्थः स एव, उरसा
उरसा जातम औरसम इति उरसा जातः औरसः इति इत्युक्ते तत्र वस्तुतः स्वशरीरादेव जातः इत्यर्थः तात्पर्यं तत्र उरः इति शब्दस्य तत्र उरः इति यत् स्थानं चेस्ट इति सः अर्थः वस्तुतः प्रसिद्धः किन्तु उरसा जातम् इत्युक्ते स्वशरीरेण स्वशरीरात् जातम् इति तत्र तात्पर्यम् औरसः औरसी पुत्री इति अपि वक्तुं शक्नुमः औरसी पुत्री चेत् औरसी इति भवति महोदय तत्र सर्वजनः सर्वे जनाः तत्र अर्धभेदः एव नास्ति खलु अथवा सर्वः जनः सर्वे जनाः तत्र अर्थभेदः नास्ति तत्र समुदायं स्वीकृत्य एकवचनप्रयोगः क्रियते तावदेव इत्युक्ते तत्र इंडिविजुअली विवक्षा नास्ति चेत् समुदायस्य विवक्षा यदि अस्ति तर्हि एकवचनप्रयोगोऽपि भवितुम् अर्हति किन्तु तत्र सर्वे इति बहुवचनप्रयोगः प्रसिद्धः अथवा कदाचित् तदेव तत्र समूहमुद्दिश्य सर्वः इति एकवचनप्रयोगः अपि कर्तुं शक्यते सामान्यतः समुदायवाचकाः शब्दाः ये ये भवन्ति ते तु एकवचने भवन्ति यथा इदानीं तत्र गणः इति तथैव इदानीं यत्किमपि समुदायवाचकशब्दाः सामान्यतः एकवचने प्रयुज्यन्ते इति कारणेन अत्रापि तथा महोदय वयं त्रिनेत्र इति वदामः खलु परन्तु त्रिनेत्र इति मूर्धन्यणकारः आगन्तव्यं परन्तु बहुत्र त्रिनेत्र इति एव दत्तं भवति तत्र कोऽपि किमपि सूत्रं वा अथवा कोऽपि नियमः अस्ति वा तत्र तत्र तु संज्ञावाचकशब्दः चेत् त्रहीणत्वं भवति इति सामान्यनियमः इत्युक्ते त्रिनेत्रशब्दः संज्ञावाचकः इति स्वीक्रियते चेत् तर्हि णत्वं भवति णकारः भवति संज्ञावाचकशब्दः न अपि तु केवलं तस्य विशेषणं शिवस्य विशेषणम् इति स्वीकृतं चेत् नकारः भवति तत्तु विवक्षाधीनं भवति यतोहि तत्र त्रि इति भिन्नं पदं नेत्र इति भिन्नं पदम् इत्युक्ते तत्र समासस्य समस्तपदं तु एकमेव किन्तु समासघटकीभूतपदानि भिन्नानि सन्ति अतः त्रि इत्यत्र रेफा यः अस्ति तेन निमित्तेन तत्र णत्वं भवति किन्तु तत्र त्रि इति शब्दः भिन्नः समासघटकीभूतः शब्दः भिन्नः नेत्रशब्दः भिन्नः अस्ति अतः त्रि इत्यस्मिन् शब्दे विद्यमानः रेफः नेत्रम् इत्यत्र विद्यमानस्य नकारस्य णत्वे इत्युक्ते णकारत्वेन परिवर्तने निमित्तं कदा भवति इत्युक्ते त्रिनेत्रशब्दः संज्ञा इति स्वीकृतं चेत् इत्युक्ते शिवस्य नाम इति स्वीकृतं चेत् यदि शिवस्य विशेषणम् इति स्वीक्रियते तर्हि णत्वं न भवति अपि तु नकारः एव अवशिष्यते त्रिनेत्रः इति भवति तदा किन्तु त्रिनेत्रः इति शब्दः शिवस्य नाम वा अथवा शिवस्य विशेषणं वा इति कथं वयं निर्णयं कुर्मः न शक्नुमः इति कारणेन उभयथापि समीचीनम् इति वक्तव्यम् अस्तु महोदय धन्यवादः अस्तु अन्यत् Kannan here. This rule, the nakaram and nakaram that you just now said, is it specific to laukika vaidika Sanskritam or it's common for both laukikam and vaidikam?
तत्र नत्वम् उभयत्रापि भवति किन्तु वेदे तु वयं पाणिनीय नियमम् अनुसृत्य किमपि कर्तुं न शक्नुमः अतः अस्माभिः नियमानाम् अनुसरणं केवलं लौकिकसंस्कृते एव कर्तुं शक्यते अतः स्वयं अस्माभिः अनुसरणं तु केवलं लौकिकसंस्कृते एव कुत्रचित् सः वदति वेदे एवं भवति वेदे एवं भवति इति किन्तु तत्र सर्वेपि नियमाः छन्दसि विकल्प्यन्ते इत्येव तत्र सर्वे नियमाः उभयत्र विकल्प्यन्ते एकं तु छन्दसि विकल्प्यन्ते द्वितीयं संज्ञासु यदि कस्यचित् नाम भवति तर्हि तत्र सर्वेपि नियमाः विकल्पेनैव भवन्ति तथैव सर्वेपि पाणिनीयनियमाः वेदेषु विकल्पेनैव भवन्ति इत्युक्ते विकल्पेन इत्युक्ते ऑप्शनल ओके जयश्री जयश्री भगिनी मोघः व्यर्थः इति अर्थः वदति खलु आम् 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 अमोघः लौकिके अबंडेंस और बहुलम समृद्धि इति अर्थे उपयुज्यते वस्तुतः सत्यं तत्र कन्नडभाषायां कन्नडभाषायाम् अपि वस्तुतः अमोघः इति तस्मिन् अर्थे प्रयुज्यते वस्तुतः अमोघः इति संस्कृते अमोघः इति शब्दस्य सफलः सफलः फलदायकः इत्यर्थः तत्र मेघदूते याञ्चा मोघा वरमधिगुणे नाधमे लब्धकामा इति तत्रापि मोघा इति शब्दस्य प्रयोगः कृतः मोघ इत्युक्ते व्यर्था इति अमोघ इत्युक्ते सफला फलवती इति Does it also carry a meaning of plenty? Amogham. That's what abundance or that's Amogham balavīryam te Ramayana shloka is there. Amogham balavīryam te Amoghaste parakramaha. Amoghaste bhavishyanti bhakti mandasya. Tatra vastutaha tatha shlokam ye rachayanti tepi tatra प्रादेशिकभाषासु यस्मिन् अर्थे तस्य शब्दस्य प्रसिद्धिः अस्ति तेन प्रभाविताः एव भवन्ति इदानीम् अहं कदाचित् तत्र संस्कृते अमोघः इति शब्दस्य सफलः इत्यर्थः इति ज्ञात्वापि कदाचित् प्लेण्टि अबण्डेण्ट् इत्यस्मिन् अर्थे कदाचित् प्रयोगं कुर्यां वक्तुं न शक्यते इत्युक्ते तत्र तु कदाचित् तथा प्रभावः भवत्येव किन्तु वस्तुतः संस्कृते अमोघः इति शब्दस्य सफलः इत्यर्थः प्रादेशिकभाषासु सः अर्थः आगतः किन्तु एतत्तु सामान्यरूपेण वक्तुं शक्नोमि संस्कृते इदानीं प्राचीनकाव्येषु कुत्रापि तत्र अधिकम् अथवा समृद्धिः समृद्धम् इत्यस्मिन् अर्थे प्रयोगः यदि अस्ति तर्हि वयं तस्मिन् अर्थेपि स्वीकर्तुं शक्नुमः संस्कृतेपि किन्तु तादृशप्रयोगः द्रष्टव्यः अस्ति वा इति अतिसर्ग दानम् अर्थः भवान् वदति खलु उत्सर्ग अति उपसर्गेण सह अर्थः परिवर्तते खलु इवन् उपसर्ग सृज धातु और सत्यं सृज धातुः सृज धातु उपसर्ग अतिसर्ग टोटली डिपेंडेंट सत्यं सत्यं तत्र उत्सर्गः इत्युक्ते त्यागः इत्यपि अर्थः अस्ति ओ उत्सर्ग अपवाद ओके उत्सर्ग त्यागः उत्सर्गः इत्युक्ते त्यागः इत्यपि अर्थः अस्ति व्याकरणे उत्सर्गः अपवादः इति विशेषरूपेण प्रयोगः तत्र तु एतत् तत्सर्वं टेक्निकल् सत्यं किन्तु लोके उत्सर्गः इति शब्दस्य त्यागः त्यागः इत्यर्थः अस्ति तथैव दानम् इत्यपि अर्थः अस्ति अतिसर्गः इत्यस्यापि तथा दानम् इत्यर्थः अत्र सः अर्थः स्वीकर्तुं शक्यते इति
उपसर्ग अदर देन प्रीफिक्स अनेक कोपि अर्थः भवति किम् उपसर्जनम् इत्युक्ते उपसर्जनम् इत्युक्ते गौणी गौणीकरणम् इत्युक्ते तस्य अप्रामुख्यं यस्य कस्यापि अप्रामुख्यं यदि वयं कल्पयामः प्रमुखं गौणम् इति वयं वदामः खलु यस्य कस्यापि गौणत्वं वयं कल्पयामः चेत् यस्य कस्यापि प्राधान्यं न कल्पयामः चेत् तर्हि तत् उपसर्जनीकृतम् इति एवं प्रयोगः अपि क्रियते उपसर्जनीकरोति गौणीकरोति इति धन्यवादः मम समयः तु अस्ति अतः भवन्तः यावदपि प्रश्नान् प्रष्टुं शक्नुवन्ति अद्य पाठेन भिन्न एकमपि शङ्का अस्ति अस्तु अस्तु सन्नन्त सन्नन्तपद लैक् चिकित्सुः आर् पाठयति पाठयति निजन्त निजन्त तस्य सन्नन्तपदम् अस्ति वा अस्ति अस्ति सर्वेषामपि वान्ट्स् टु टीच वन् हू लैक्स् टु टीच तत्र पिपाठयिषति इति भवति तत्र पिपाठयिषुः इच्छुः सत्यं सः पिपाठयिषुः तत्र पिपठिषति इत्युक्ते पठितुम् इच्छति पिपाठयिषति इत्युक्ते पाठयितुम् इच्छति तथैव चिकीर्षति इत्युक्ते कर्तुम् इच्छति चिकारयिषति इत्युक्ते कारयितुम् इच्छति चिकारयिषुः पुल्लिङ्गशब्दः वा या काम् स्त्रीलिङ्गिकारयिषुः पुल्लिङ्गशब्दं तत्र पुल्लिङ्गे स्त्रीलिङ्गे च समानं नपुंसकलिङ्गे चिकारयिषु इति तत्तु चिकीर्षुः इत्यत्र यथा तथैव तत्र तु कोऽपि भेदः नास्ति चिकीर्षुः इत्यत्रापि पुंलिङ्गे चिकीर्षुः स्त्रीलिङ्गेऽपि चिकीर्षुः इत्येव नपुंसकलिङ्गे चिकीर्षु इति विसर्गरहितं रूपम् अतः सर्वेषामपि निजन्तानां सन्नन्तरूपाणि भवन्ति सर्वेषां रूपाणि मा पृच्छतु अहं तथा सर्वेषां न स्मरामि किन्तु सर्वेषां सन्नन्तरूप सर्वेषां निजन्तानां सन्नन्तरूपाणि तु भवन्ति एव तेषां क्रियापदमपि भवति खलु यथा जिज्ञासते भवति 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 सत्यं तिङन्तरूपाणि कृदन्तरूपाणि सर्वाणि भवन्ति the meaning of this padam arya aryah does it have different connotations in different places or aryah iti shabdasya vastutah aryah iti shabdasya vastutah susanskrutah ityarthah cultured tatra तत्र अभिज्ञानशाकुन्तले दुष्यन्तः वदति मम आर्यं मनः एतस्याम् अनुरक्तमस्ति इति कारणेन एषा प्रायः क्षत्रियैः परिणेतुं योग्या एव स्यादिति शकुन्तलायाः विषये तत्र मम आर्यं मनः इति आर्यं मनः इत्युक्ते मम सुसंस्कृतं मनः इति अतः आर्यशब्दस्य वस्तुतः अर्थः सुसंस्कृतः इति आर्यपुत्रः the meaning is husband that's one आर्यपुत्रः इति तस्य संपूर्णस्य शब्दस्य अर्थः तत्र स्वीकरणीयः husband पतिः इत्यस्मिन् अर्थे तस्य प्रयोगः क्रियते that should be a son of आर्यस्य पुत्र son of a nobleman right okay no, but आमामां तत्र विग्रहवाक्यं तथैव वक्तव्यम् आर्यस्य पुत्रः आर्यपुत्रः इति किन्तु
किन्तु आर्यपुत्र है इति तत्त समस्त पदम तत्र पतिमुद्दिश्य एव प्रयुज्यते संबोधनार्थम एवं पतिं संबोधन एवं ललिता कुमारी भगिनी कोऽपि प्रश्नः अस्ति वा न न महोदय अस्तु अन्ये सर्वेपि पृष्टवन्तः रामचन्द्रन् महोदयस्य अन्यः कोऽपि प्रश्नः अस्ति वा न न महोदय तर्हि श्रीवाणी भगिनी एव पृच्छतु किमपि तत्र गतसप्ताहे मम कासः आसीत् इति कारणेन इदानीमपि पूर्णं न गतं तथापि गतसप्ताहे अधिकम् अहं वक्तुं न शक्तवान् अतः अस्मिन् सप्ताहे तु चिन्ता नास्ति प्रश्नः समाप्तः चेत् समापयितुं शक्नुमः चिन्ता नास्ति समापयतु महोदय अस्तु अस्तु तर्हि शान्तिमन्त्रं वदामि सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः धन्यवादः महोदय धन्यवादः महोदय धन्यवादः महोदय स्वागतं स्वागतं शुभरात्रिः सर्वेभ्यः शुभरात्रिः सर्वेभ्यः धन्यवादः महोदय टेक केयर विद द दिल्ली पोल्यूशन एंड विंटर योर वॉइस यस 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 यस